सदा त्वदीयाः दयातरङ्गानुचराकटाक्षाः श्रोत्रेषु पुंसाम् अमृतं क्षरन्तीं सरस्वतीं संस्थितकामधेनुम् मे देव सदा त्वदीयाः दयातरङ्गानुचराकटाक्षाः श्रोत्रेषु पुंसाम् अमृतं क्षरन्तीं सरस्वतीं संस्कृतकामधेनुम् वन्दिताय नमः। ॐ सुदर्शनाय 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 नमः। ॐ सुदर्शनाभिवर्णनम् ऐक्येन द्वादशानाम् अशशिरमहसां दर्शयन्ति प्रवृत्तिं दत्सस्तलोकलक्ष्म्याः किलकैवमुखे पद्मरागद्रवेण देयादैतेयदर्प शक्तिकरणनप्रीतां भोजनाभिः नाभिर्नाभित्वमुर्व्याः सुरप्रतिविभवस्पर्शि सौदर्शभद्रा प्राणनाथाय श्रीजगन्नाथाय मङ्गलम् उल्लासपल्लविदपालित सप्तलोकी निर्वाहापूर्णकृतनेमकटाक्षलीलां श्रीरङ्गहर्मितनमङ्गलदीपरेखां श्रीरङ्गराजमहिषीं श्रियमाश्रयामः। सोच्चिष्टमालिका बन्धगन्धबन्धुरजिष्णवे श्रीचित्तनो न्यायैक्यमङ्गलम् मङ्गलं चक्रराजाय महनीयगुणाब्धये स्मनाभकरां भोजपरिष्काराय मङ्गलम् श्रीनगर्यां महापुर्यां ताम्रपर्णित्यरेतुरे श्रीगोपाय मङ्गलं सर्वैराचार्यै सत्कृतायास्तु मङ्गलं सुदर्शन भगवान्। Patulahu